नमो नमः अहम् किञ्चित् प्रदत्तस्य विषयोपरि दैवीसम्पद्विमोक्षाय वदितुम् इच्छामि। दैवीसम्पद् विमुक्तये एव भवति। यत्र दैवीसम्पदः भवन्ति तत्र मनुष्यः विमुक्तिं प्रति गमिष्यन्ति। मनुष्यः गमिष्यति, कुत्र गमिष्यति? विमुक्तिं प्रति। केन गमिष्यति? दैवीगुणैः, दैवगुणैः एव मनुष्यः विमुक्तिं प्रति गच्छति। यदि दैवगुणस्य एव पर्यायः समायाति तदा दैवगुणेन के गुणाः समायन्ति? अतिमानिता, अद्रोह, शौचं, धृतिः, क्षमा, त्यजः, चापलं, ह्रीः, मार्दवम्, अललुप्तो, अललुप्तत्वं, दया, अपयिशुनं, शान्तिः, त्यागः, क्रोधः इत्यादयः गुणाः एव समागच्छन्ति। एते सर्वे गुणाः दैवी सम्पद् स्वरूपाः सन्ति। अतः मनुष्यस्य कृते दैवी सम्पद् भोगितव्या, उपभोक्तव्या, अत्र सन्देहो नास्ति। यः यथैव शिष्टम् आचरति सः तथैव फलं प्राप्नोति। कथं मनुष्यः श्रद्धावान् भवति, सत्त्वस्य अनुरूपः भवति, यस्मिन् मनुष्ये यथा श्रद्धा भवति सः श्रद्धानुसारं कार्यं करिष्यति। श्रद्धा किं भवति? किमपि कार्यं कर्तुं मनसि आग्रहो भवति। आग्रहानुसारं यदा मनुष्यः पवित्रं कार्यं करोति तदा तस्य कल्याणं भवति। श्रद्धामयं पुरुषः, अयं श्रद्धामयः पुरुषः यस्मिन् श्रद्धां धारयति, स्थापयति, तत्रैव सः फलवान् भवति। अतः श्रद्धा गुणानाम् उपरि षष्ठस्वरूपा वर्तते इति सप्तदशाध्याये तृतीयश्लोके कथिता अस्ति। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयं पुरुषो यो यत्सद्ध स एव सः। सत्त्वानुरूपा सर्वस्य, सत्त्वस्य अनुरूपा एव श्रद्धा भवति। यः यथा मनुष्यः अस्ति, यः मनुष्यः यथा अस्ति, यादृशः अस्ति, तस्य श्रद्धा अपि तादृशी भवति। श्रद्धामयं पुरुषः सर्वत्र विजयते। अतः श्रद्धया सह कदापि अमेलनं न भवेत्। यथा श्रद्धा तथैव कार्यं करणीयम्, श्रद्धानुसारं कार्यं विहितं भवति। विहितं कार्यम् एव श्रद्धानुसारं भवति। अतः अस्माकं मनसु श्रद्धायाः अनुसारं कार्यं करणीयमिति चिन्तयन्तु। एकस्य मनुष्यस्य श्लोकपाठे, स्तुतिपाठे वा आग्रहः अस्ति। एतादृशः मनुष्यः स्तुतिं कर्तुं, श्लोकं पठितुं, गीतं पठितुम्, आध्यात्मिकं कवितां पठितुम्, आध्यात्मिकीं कवितां पठितुम् एव अनुमतिः देया। एतादृशः मनुष्यः भक्त्या सह, पवित्रतया सह यदा पठनं करिष्यति, पाठनं करिष्यति, मौनत्वेन अपि गास्यति, यदा गायनं करिष्यति, तदा एव तस्य उत्तमाः गुणाः वर्धिष्यन्ते।
आह्वानेन एव मनुष्यस्य हृदयं शान्तं भवति। अतः आह्वानं कर्तव्यं, स्तुतिः कर्तव्या, पठनं कर्तव्यं, मित्रेण सह पाठनमपि कर्तव्यम्। एतेन अस्माकं सद्गुणाः वर्धन्ते। अतः सद्गुणानां वर्धनाय अस्माभिः चेष्टा करणीया। यस्य मनसि यादृशी श्रद्धा भवति तस्य कार्यमपि तादृशं भवति। अतः श्रद्धावान् विजयते, श्रद्धा एव विजयते, श्रद्धालुः उत्तमः भवति। वयं सर्वैः श्रद्धालुः भवितव्यः। श्रद्धावान् एव अस्मिन् संसारे आदरणीयः भवति इति कथनस्य अर्थः, श्रद्धा एकः सद्गुणः अस्ति, यत्र सद्गुणः श्रद्धा अस्ति तत्र विजयः अवश्यं भविष्यति। श्रद्धावान् लभते ज्ञानं कथ्यते, यः मनसि श्रद्धां धारयति सः ज्ञानं लभते, यः ज्ञानं लभते सः परमात्मनः स्वरूपं जानाति, यः परमात्मनः स्वरूपं जानाति सः परमात्मा परमात्मनः सह सम्मिलति, परमात्मनः बोधनं तस्य कृते भवति। यः परमात्मस्य बोधनं जानाति परमात्मना सह एकाकारकरिता भवति, अत्र सन्देहः नास्ति। अतः श्रद्धावान् एव अस्मिन् संसारे विजयते। अयं श्लोकः बहु सुन्दरः रमणीयः अस्ति अस्मिन् प्रसङ्गे। सत्त्वानुरूपः सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषो यो यत्सद्धः स एव सः। नमो नमः।